गायत्र्यै गायत्रङ्गायत्रादुर्वागोऽस्त्रवृतो रथन्तरगौरथन्तराद्वसिष्ठर्त्वया प्राणं गृह्णामि प्रजाभ्यो यं दक्षिणा विश्वकर्मा तस्य मनो वैश्वकर्मणं ग्रीष्मो मानसस्त्रिष्टु ग्रैष्मी भैडभैडादन्तर्यामोऽन्तर्यामात् पञ्चदशः पञ्चदशात् बृहद्बृहतो भरद्वाजऋषिः प्रज गृहीतया त्वया मानाः तत्सवितुस्तत्सवितुर्वरेण्यं वरेण्यं सवितुस्तत्सवितुर्वरेण्यं वरेण्यं वरेण्यं सवितुस्सवितुर्वरेण्यं भर्गो भर्गो वरेण्यं सवितुस्सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य वरेण्यं वरेण्यं भर्गो देवस्य भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि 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 धियो यो यो धियो यो यो नो यो धियो धियो यो नो यो नो प्रचोदयात् प्रचोदयात् नो यो नः प्रचोदयात् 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 नो नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् आयाति यात्यायाति वृषभो वृषभो यात्यायाति वृषभः याति वृषभो वृषभो याति याति वृषभस्तु विष्मान् वृषभो याति याति वृषभस्तु विष्मान् वृषभो वृषभस्तु विष्मान् धाता धातातु विष्मान् वृषभो वृषभस्तु विष्मान् धाता तु विष्मान् धाता धातातु विष्मान् धाता वसूनां धातातु विष्मान् दाता वसूनां दाता देवावसूनां बृहेतः पुरोहेतो वसूनां दाता दाता वसूनां बृहेतः वसूनां बृहेतः पुरोहेतो वसूनां बृहेतो रोहन्नरहं बृहेतो वसूनां पुरोहेतो रोहन्न पुरोहेतो रोहन्नरहं बृहेतः पुरोहेतो रोहन्न पुरोहेत इति पुरोहेतः अरोहन्नित्यरोहन्न सहस्राक्षोगात्रभिद्वात्रभित्सहस्राक्षसहस्राक्ष गोत्रभिद्वज्रबाहुर्वज्रवास्तहस्राक्षसहस्राक्षोगात्रभिद्वज्रबाहुः सहस्राक्ष इति सहस्राक्षः गोत्रभिद्वज्रबाहुर्वज्रवाहगात्रभिद्वात्रभिद्वज्रबाहुरस्मात् वज्रवाहुर्गात्रभिद्वात्रभिद्वज्रबाहुरस्मात् गोत्रभिदिति गोत्राभिदे वज्रवाहरस्मात् वज्रवाहुर्वज्रवाहरस्मासु देवो देवो अस्मासु वज्रवाहुर्वज्रवाहरस्मासु देवः वज्रबाहुरिति वज्राबाहुः अस्मासु देवो देवेष्वस्मासु देवः देव इति देवः असन्त्वा सत्येन परिषिञ्जामीति सायं परिषिञ्जति सत्यं दत्तेन परिषिञ्जामीति प्रातः अग्निर्वा अर्पम् असावादित्यः सत्यम् अग्निमेव तदादित्येन सायं परिषिञ्जति अग्निनादित्यं प्रातः सः यावदः रात्रे भवतः तावदस्य लोकस्य नार्थर्नरिष्टिः नान्तो न पर्यन्तोऽस्ति यस्यैवं विदिशोऽग्निहोत्रं जुष्पदि यौतेन देवं वेद तत्सवितुर्वरेण्यो भर्गो देवस्य धीमहि